हरिः ॐ गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत शृण्वन्नो दिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविक्रवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ शान्ति शान्ति शान्तिः। ॐ हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः परिदेव आसीत् सदाधार पृथिवीर्या हिमाय अभिशाविदेम। ॐ उमामहेश्वराभ्यां नमः। यः प्राणदो निमिषदो महित्वैकयिद्राजा जगतो बभूव शयीसे अस्य द्विपदश्चतुष्पदः कस्मै देवाय अभिशाविदेम। ॐ उमामहेश्वराभ्यां नमः। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादुषीमदः सुरुचोपेन आवह सबुद्धिया उपमा अस्य विष्टा सदश्च योनिमसदश्च विवह। ॐ उमामहेश्वराभ्यां नमः। ॐ महीद्यौ गिरिजन इमं यज्ञं विविक्षतां पितृदान्नो बलीमभिः। ॐ उमामहेश्वराभ्यां नमः। ॐ उपश्वासय पृथिवीमुदध्यां कुरुत्रावे मरुदां विष्टितं जगद सदुन्दुभे सयोरिन्द्रेण देवे दुरार्धवीयो अपसेद शत्रून्। ॐ उमामहेश्वराभ्यां नमः। अग्नेनय सुवताराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्नमूर्तिं विदेम। ॐ उमामहेश्वराभ्यां नमः। यादे अग्निया उद्रिया तनोस्तयान पाहि स्वाहा। ॐ उमामहेश्वराभ्यां नमः। ॐ इमं यमप्रस्तरमाहि सीदाङ्गिरोऽपि पितृभिः संविधानः आत्वामन्द्रा आत्कविशस्तावगन्धेन राजन् अभिषामादयस्व। ॐ उमामहेश्वराभ्यां नमः। लघुन्यासम्। ॐ अगात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रगम् गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्गं नागयज्ञोपवीतिनम् व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजडाशिखामुद्योतधारिणम् वृषस्कन्दसमारूढं उमादेहार्धधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो भजनमागभेत् रुद्रस्थानार्चनाभिषेकविधिं ख्यास्यामः। आदिदेव तीर्थे स्नात्वा उदेत्य शुचि प्रयुतो ब्रह्मचारी शुक्लवासा देवामिमुगस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मातिष्ठतो
पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हरस्तिष्ठतु बाहोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतो कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतु नयनयो चन्द्रादित्यौ तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रा तिष्ठन्तो मूर्धन्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतो शिखायां वामदेवास्तिष्ठतु पृष्ठे पिनाकी तिष्ठतो पुरतः शूली तिष्ठतु पार्श्वयोः शिवा शङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वदोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतो सर्वेषु सर्वा देवता यदा स्थानं तिष्ठन्तु मां रक्षन्तु अग्निर्मे वायुस्सिरः वाक्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे शिदः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि शिरः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे सिदाः श्रोत्रगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि स्थिताः तेजो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिवि मे शरीरे सिदाः शरीरगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि औषधिवनस्पतयो मे लोमसु स्थिताः सोमायि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले शिरः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्धनि स्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ शिरः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराभूतमाकात् विश्वानरोरश्मिभिर्वा विधानः अन्धस्तिष्ठत्वमृतस्य गोपाः अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्घर्षणमूर्तिस्वरूपो यो सावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेदि शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्वात्मने अस्त्राय फट भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् आपातालनभस्तलान्दभुवन ब्रह्माण्डमाविस्फुर ज्योतिस्फोलिङ्गमौलिविलसत् पूर्णेन्दुवान्दामृतैः हस्तोगाप्लुतमेकमीशमनिशं रुद्रानुवागाञ्जपन्
ध्यायेन्नीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहावसित इव रुचा भासमाना भुजङ्गैः कण्ठे काला कबर्दा कलिदशशिखराश्चण्डकोदण्डहस्ताः कृच्छारुद्राक्षमाला प्रकटितविभवा शाम्भव मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् ॐ गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान चिन्वन्नोदिभिः सीदसादनम् श्रीमहागणपतये नमः चञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे इन्दा च मे धर्ता च मे क्षेमश्च मे हृदिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च मरुदञ्च मे मृदञ्च मे लक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुक्तञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवहुतोत इषभे नमः नमस्ते अस्तु तन्वने बाहुभ्यामुत ते नमः यात इषुः शिवतमा शिवं बभूव ते धनुः शिवाचरम्याया तव तया नो रुद्रमृडया याते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाचन्तमया गिरिशन्तापि चाकशीः यामिषं गिरिशन्तहस्ते विभक्ष्यस्तवे शिवां गिरित्रतां कुरु मायुंसि पुरुषं जगद शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असद अग्रगोचदधिवक्ता प्रथमो दैव्योऽभिषद अनेकश्च सर्वान् जन्मैः सर्वाश्च यादु धान्यः असव्यक्ताम्रो अरुण उदभभृ सुमङ्गलः ये चेमागुं रुद्रा अभिगो दिक्षु सिदा सहस्रशो वैशागुं हेड ईमहे असव्यो वसर्पदि नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानो अन्धेभ्यो करन्नमः प्रमुञ्चदन्वनस्त्वमुभयोराग्नियोर्जाम् याश्च देहस्तैश्च वपरादा भगवो वपा अवतत्य धनुस्त्वगं सहस्राक्षदेषु दे निशील शल्यानामुखा शिवो न सुमना भवा विज्यं धनुःखवर्धिनो शल्यो बाणवागं उदा अनेशन्नस्येषव आहुरस्य निषङ्गतिः यादे धर्मेडुत्तमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय कृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो येदिरस्मान् पृणक्तु विश्वदः अधो यैषु दिस्तवारे अस्मन्निदेहिदम्
नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यभावे सेनान्ये दिशां च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्चराय तुषीमदेवदीनां पदये नमो नमः व्याधिनेनानां पदये नमो नमो योगेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्यै जगदां पदये नमो नमो रुद्राय तथाविने क्षेत्राणां पदये नमो नमः सूताय हन्द्याय वनानां पदये नमो नमो रोहिताय कपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पदये नमो नमो भुवन्दये वारिवस्कृताय औषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दयदे भक्तीनां पदये नमो नमः कृष्णवीताय धावते सत्त्वनां पदये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पदये नमो नमः खगुबाय निचङ्गिने सेनानां पदये नमो नमो निषङ्गिनै सुधिमदे तस्कराणां पदये नमो नमो वञ्चदे परिवञ्चदे तायूनां पदये नमो नमो निचेरवे परिचरायारण्यानां पदये नमो नमः शिखाविभ्यो जिगावं सद्भ्यो मुष्णकां पदये नमो नमो सिमभ्यो नक्तञ्जरभ्यः प्रकृन्दानां पदये नमो नमः उष्णेशिने गिरिचराय कुलुञ्जानां पदये नमो नमः शुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो विसर्जभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सभभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो शपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यः त्रिगंहतेभ्यश्च वो नमो नमो गृह्सेभ्यो गृह्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो हृदेभ्यो हृदेभ्यश्च वो नमो नमो हृदेभ्यो हृदपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहीद्रभ्यश्च वो नमो नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्यकृद्भ्यश्च वो नमो नमो मृगयोभ्यः शनिभ्यश्च वो नमो नमः शभ्यः शपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः
कवर्दिने च विप्तकेशाय नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय शिविविष्टाय नमो मीडुष्टमाय चेषुमदे च नमो हृत्साय च वामनाय च नमो बृहदे च वक्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आचवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय चावसन्याय च नमः षोडश्याय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो जग्यमाय च वल्पाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः सौख्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः शवाय च प्रतिशवाय च नमः आशुषेणाय चाचुरदाय च नमः शूराय चावविन्ददे च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः सुदाय च सुदसेनाय च नमो दुन्दुभ्याय चानन्याय च नमो विष्णवे च प्रमृषाय च नमो दूताय च प्रहिदाय च नमो निषङ्गिने च श्रुतिमदे च नमः श्रेष्ठे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः पाठ्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्याय च नमः गोप्याय च वट्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय चादप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय चारुणाय च नमः शङ्घाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाद्याय च नमः षष्ट्याय च फेण्याय च नमः सिगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपत्याय च नमः विविंशिलाय च क्षेणाय च नमः कवर्दिने च कुलस्थये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुं संव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च विघ्नदे च नमः आभिददे च प्रथिददे च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनीहतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मारोमो येषां किञ्चनाममद याते रुद्रशिवा तनु शिवा विश्वा अभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे
इमागुं रुद्राय तवसे कवर्तिने क्षयद्वीराय प्रभरामहे मतिम् यदा नः शमसद्विपदे चतुष्पदे विश्वम्भुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्तुते क्षयद्वीराय नमसा विधेमदे यश्चञ्चयोच्चमनुराय जे पिता ततः श्याम तव रुद्र प्रणीतौ मानो महान्दमुदमानो अर्भकं मान उक्षन्दमुदमान उक्षितम् मानोवती पितरं मोतमादरं प्रियामानस्तनुवो रुद्र ईरिषः मानस्तोके तनये मान आयुषि मानो गोचुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदे हविष्मन्धो नमसा विधेमदे आराते घोज्ञ उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु यक्षाचनो अधिजदेवभ्यूयिता च नः शर्म यच्छद्विवर्गाः स्तुयेषु दङ्गत्त सदयुवानं मृगन्न भीममुग्रम् मृडाचरित्रे रुद्रस्तमानो अन्यन्दे अस्मिन्निव बन्धुसेनाः परिणो रुद्रस्य एतर्विणक्तु परित्वेषस्य दुर्मदिरकायोः अवस्थिरामगवद्भ्यक्तनुष्वमीड तोकाय तनयाय मृडया मीडुष्टमशिवतमः शिवो न सुमना भवा परमे वृक्ष आयुधन्निकाय कृत्तिं वसान आचर विनागं बिभ्रदागहि विगिरिदविलोहित नमस्ते अस्तु भगवा यास्ते सहस्रगुम् एकयोन्यमस्मिन्निव बन्धुता सहस्राणि सहस्रचोस्तव एकयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषां सहस्रयोजने वदन्वानि तन्मसे अस्मिन् महत्यर्णवेन्दरीक्षे भवा अधि नीलग्रीवाशिखण्डाः शर्वा अधः क्षमाचराः नीलग्रीवाशिखण्डादिवगं रुद्रा उवर्षिताः ये वृक्षेषु सस्मिञ्चदा नीलग्रीवा विलोहिताः ये भूतामामतिपदयो विचिकासखवर्दिनः अन्येषु विविद्यन्ति पात्रेषु विबधो जनान् ये पदां पदिरक्षय ऐलभृदाय व्युदः ये तीर्थानि प्रचरन्ति श्रीगावन्दो निषङ्गिणः य एदावन्दश्च भूयागुंसश्च दिशो रुद्रागुंसहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्या ये एन्दरीक्षे ये दिवि येषा मन्नं वादो वर्षमिषवस्तेभ्यो दश प्राजेर्दश दक्षिणा दश प्रदेशेर्दशोदीचेर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं द्विष्मो यश्च नो द्वेष्टितं भोजम्भे ददामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुय औषधीषु यो रुद्रो विश्वाभुवन विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु यस्य शुश्रुतन्वायो विश्वस्य चैविवेशजस्य यक्ष्वामहेसौ मसाय रुद्रं नमोभिर्देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेद
जोयगं शिवाभिमर्शनः वेदे सहस्रमयुधं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा शान्तकः तेनान्नेनाप्यायस्व ॐ शान्ति शान्ति शान्तिः ॐ अग्नाविष्णु सजोषसे मावर्धन्तु वाङ्गिरः दुर्गे देवी रागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीदिश्च मे क्रतुश्च मे स्वरश्च मे शोकश्च मे सावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्जम आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे तानि च मे परुगुञ्चि च मे शरीराणि च मे चञ्जम आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षा च मे राहुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुभदञ्च मरुद्धञ्च ऋद्धिश्च मे क्लिप्तञ्च मे क्लिप्तिश्च मे मदिश्च मे सुमदिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्दा च मे दत्ता च मे क्षेमश्च मे कृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे न्याक्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मे हृदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ऊच मे सोनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे दैत्यञ्च औद्भिद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे पूयवाश्च मे नञ्च मे चुश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुग्धाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे
वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे वीरुदश्च औषधयश्च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे बोधं च मे बोधिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे तश्च म एमश्च म इतिश्च मे गतिश्च मे भक्तिश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे शिनौ च म इन्द्रश्च मे मरुदश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे दिपदिश्च म उपागुंशुश्च मे दर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाग्निवदश्च मे आर्योजनश्च मे ऋत्मश्च मे वर्गिश्च मे वेदिश्च मे निष्क्रियाश्च मे सुजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उभरवाश्च मे ऋषवणे च मे रोणकलशश्च मे वायव्यानि च मे भूलपृच्छ म आदवनीयश्च आग्नीन्द्रं च मे गविर्दानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशदाश्च मे बहुलश्च मे सुगाकारश्च मे अग्निश्च मे कर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे चौश्च मे चक्रीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रगन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रविश्च मे त्रवी च मे दित्यवाक्ष मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाक्ष मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च उक्षा च मे वसा च म ऋषभश्च मे वेगश्च मे नड्वाञ्च मे धेनुश्च म आयु यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षु यज्ञेन कल्पतां विश्वोत्तै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे
त्रयोविगुंसतिश्च मे पञ्चविगुंसतिश्च मे सप्तविगुंसतिश्च मे नवविगुंसतिश्च म एकत्रिगुंसश्च मे त्रयस्त्रिगुंसश्च मे चतुस्सश्च मे षौज मे द्वादशच मे षोडशच मे विगुंसतिश्च मे चतुर्विगुंसतिश्च मे अष्टाविगुंसतिश्च मे द्वात्रिगुंसश्च मे षट्त्रिगुंसश्च मे चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मे अष्टाचत्वारिगुंसश्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धाश्च व्यश्नियश्च ध्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च दामदानि शगुंसि षद्विश्वे देवासोक्तवाज पृथिवीमा धर्मामायुगुंसेर्मधुजनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाजमुद्यासुगं शुश्रूषेण्याः मनुष्येभ्यस्तम्मा देवा अवन्तु शोभाय पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमः च रुद्राय रुद्राय च नमः नमो नमश्च नमः ताम्राय ताम्राय नमश्च नमः ताम्राय नमस्ताम्राय ताम्राय नमो नमः ताम्राय च नमोम्राय नमो नमः ताम्राय च ताम्राय च ताम्राय ताम्राय च रुणाय रुणाय च ताम्राय ताम्राय च रुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च रुणाय च चारुणाय रुणाय च नमो नमश्च रुणाय रुणाय च नमः च नमो नमश्च च नमः शङ्गाय शङ्गाय नमः च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमः च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नमः उग्रायोग्राय नमश्च च नमः उग्राय नमः उग्राय उग्राय नमो नमः उग्राय च उग्राय नमो नमः उग्राय च उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमः च भीमाय भीमाय च नमः नमो नमश्च नमो अग्रे वदाय नमश्च नमो अग्रे वदाय नमो अग्रे वदाय नमो नमो अग्रे वदाय च चाग्रे वदाय नमो नमो अग्रे वदाय च अग्रे वदाय च चाग्रे वदाय अग्रे वदाय च दूरे
बदाय दूरे बदाय चाग्रे बदाय अग्रे बदाय च दूरे बदाय अग्रे वधायेत्यग्रे वधाय दूरे बदाय च दूरे बदाय च दूरे बदाय च दूरे बदाय च दूरे वधाय च दूरे वधाय च नमो नमश्च दूरे वधाय च नमः दूरे वदायेति दूरे वधाय च नमो नमश्च च नमो हन्द्रे नमश्च च नमो हन्द्रे नमो हन्द्रे हन्द्रे नमो नमो हन्द्रे च हन्द्रे नमो नमो हन्द्रे च हन्द्रे च हन्द्रे च हनीयसे च हन्द्रे च हनीयसे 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 च अनीयसे च अनीयसे च अनीयसे च हनीयसे च हनीयसे च नमो नमश्च हनीयसे च नमः नमो नमश्च नमो वृक्षेभ्यो नमश्च नमो वृक्षेभ्यः नमो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो हरिकेशेभ्यो नमस्ताराय नमो हरिकेशेभ्यो नमस्ताराय हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय नमो नमस्ताराय नमः ताराय नमो नमस्ताराय नमः शम्भवे नमस्ताराय नमः शम्भवे नमः शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च मयो भवे च शम्भवे च मयो भवे शम्भव इति शम्भवे मयो भवे च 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 नमो नमः च मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शङ्गाय च नमः शङ्कराय नमः शङ्कराय नमो नमः शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय च मयस्कराय च शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च नमो नमः च मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमश्च नमः शिवाय नमश्च नमः शिवाय नमः शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय च शिवतराय च शिवाय च शिवतराय च शिवतराय च शिवतराय च
शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवा तराय च नमो नमश्च नमस्तीध्याय तीध्याय नमश्च नमस्तीध्याय नमस्तीर्थ्याय तीर्थ्याय नमो नमः तीर्थ्याय च तीर्थ्याय नमो नमः तीर्थ्याय च तीर्थ्याय च तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च तीर्थ्याय तीर्थ्याय च कूल्याय चकूल्याय कूल्याय च चकूल्याय च चकूल्याय च चकूल्याय च कूल्याय च कूल्याय कूल्याय च नमो नमश्च कूल्याय कूल्याय च नमः च नमो नमश्च च नमः पार्याय पार्याय नमः च नमः पार्याय नमः पार्याय पार्याय नमो नमः पार्याय च पार्याय नमो नमः पार्याय च पार्याय च पार्याय पार्याय च वार्याय वार्याय च पार्याय पार्याय च वार्याय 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 च वार्याय च वार्याय च वार्याय च अवार्याय च वार्याय वार्याय च नमो नमश्च वार्याय वार्याय च नमः नमो नमश्च नमः प्रदरणाय प्रदरणाय नमश्च नमः प्रदरणाय नमः प्रतरणाय प्रतरणाय नमो नमः प्रतरणाय च प्रतरणाय नमो नमः प्रतरणाय च प्रदरणाय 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 चोत्तरणायोत्तरणाय प्रदरणाय प्रदरणाय चोत्तरणाय प्रतरणायेति प्रतरणाय चोत्तरणायोत्तरणाय च चोत्तरणाय च चोत्तरणाय च चोत्तरणाय च उत्तरणाय च चोत्तरणायोत्तरणाय च नमो नमः चोत्तरणायोत्तरणाय च नमः उत्तरणायत्युत्तरणाय च नमो नमश्च च नमः आतार्याय तार्याय नमश्च च नमः आतार्याय नम आतार्याय तार्याय नमो नम आतार्याय च तार्याय नमो नम आतार्याय च आतार्याय च तार्याय तार्याय च लाद्याय लाद्याय च तार्याय तार्याय च लाद्याय आतार्येत्या आतार्याय चालाद्याय लाद्याय च चालाद्याय च चालाद्याय च चालाद्याय च आलाद्याय च चालाद्याय लाद्याय च नमो नमश्च लाद्याय लाद्याय च नमः आलाद्यायेत्या लाद्याय नमो नमश्च नमः षट्प्याय षट्प्याय नमश्च नमः षट्प्याय नमः षट्प्याय षट्प्याय नमो नमः षट्प्याय च षट्प्याय नमो नमः षट्प्याय च षट्प्याय च षट्प्याय षट्प्याय च फेन्याय फेन्याय च षट्प्याय च फेन्याय च फेन्याय फेन्याय च फेन्याय च फेन्याय च फेन्याय च फेन्याय च फेन्याय फेन्याय च नमो नमश्च फेन्याय फेन्याय च नमः च नमो नमश्च च नमः सिगत्याय सिगत्याय च नमश्च च नमः सिगत्याय नमः सिगत्याय सिगत्याय नमो नमः सिगत्याय सिगत्याय नमो नमः सिगत्याय च सिगत्याय च सिगत्याय सिगत्याय च प्रवाक्याय प्रवाक्याय च सिगत्याय सिगत्याय च प्रवाक्याय
प्रवाक्याय प्रवाक्याय जज प्रवाक्याय जज प्रवाक्याय जज प्रवाक्याय च प्रवाक्याय जज प्रवाक्याय प्रवाक्याय च प्रवाक्यायेति प्रवाक्याय चेति च ॐ शान्ति शान्ति शान्तिः പുരുഷ സൂക്തം ശ്യാമയ്ക്ക് കൊടുക്കാൻ ശ്യാമ ആ കുട്ടി എന്താ സ്വന്തം വെച്ചാണ് പിന്നിലോ മായ പിന്നിൽ ദേവി എവിടെയുണ്ട് ദേവി അതെ ഇതുണ്ടോ എന്താണ് ശ്രീസൂക്തം ഉണ്ടോ ആ ഇത് കഴിഞ്ഞിട്ട് മറ്റേ ഈ കുട്ടി ചൊല്ലിക്കൊണ്ട് അത് കഴിഞ്ഞ് അങ്ങോട്ട് കൊടുക്കാം पादोऽस्येहाभवात् पुनः तदो विश्वं व्यक्रामद शासनानशने अभि तस्मात् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यदा पश्चात् भूमि
प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्च दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताभि तस्य दृष्टाभिदधद्रूपमेधि तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे प्रीष्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ शान्ति शान्तिः ॐ जातवेदसे सुनवामसो ममरादीयतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोजनि कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननाव दुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानो स्माकं बोध्यविदातनूनाम् पृतनाजिदगुं सहमानमुग्रमग्निगुं भुवेम परमात्सदस्ताद् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीढ्यो अध्वरेषु सनाच होता नव्यश्च सत्सि
स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषित्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवी लोक इह मादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भव स्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः ॐ शान्ति शान्ति शान्तिः विश्वरूपः छन्दोभ्योऽधमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विजर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः ॐ
मेधा देवी जुषमाणान् आगात् विश्वाची भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदधे सुवीराः त्वया जुष्ट ऋषिर्भवति देवि त्वया ब्रह्म गदश्रीरुदत्वया त्वया जुष्टश्चिद्रं विन्दते वसुसानो जुषः सत्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधां देवी सरस्वती मेधा मे अश्विनावुभावादत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीं मेधा सरस्वती सा मां मेधा सुरभिर्जुषरागः स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधा सुप्रतीगाजुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददात् मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं ददात् मयि मेधां मयि प्रजां मयि सूर्यो व्राजो ददातु ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वरा अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वरा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरा हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु ॐ शान्ति शान्ति शान्तिः समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः